अथ एकोनविंशोऽध्यायः। हरिः ओं। स्वाद्विन्त्वा स्वादुनातिव्रान्तिव्रेणामृतामृतेन मधुमतीं मधुमता सृजामि सग्गु सोमेन। सोमोऽश्विभ्यां पच्यस्व सरस्वत्यै पच्यस्वेन्द्राय सुत्राम्णे पच्यस्व। परीतो खिञ्चता सुतग्गु सोमोज उत्तमग्गु हविः। दधन्वाजो नर्जो अप्स्वन्तरा सुखाव सोममद्रिभिः। वायोः पूतः पवित्रेण प्रत्यांक् सोमो अतिद्रुतः। इन्द्रस्य जुज्यः सखा वायोः पूतः पवित्रेण प्राङ्क् सोमो अतिद्रुतः। इन्द्रस्य जुज्यः सखा पुनातिते परिसृतग्गु सोमग्गु सूर्यस्य दुहिता। भारेण शश्वतादना ब्रह्मक्षत्रं पवते तेज इन्द्रियग्गु सूरया सोमः सुत आसुतो मदाय। शुक्रेण देवदेवताः पिप्रेग्धिरसेनान्नं यजमानाय देहि। कुविदङ्गजवमन्तो जवञ्चिद्यथा दन्त्यनुपूर्वं वियूय। इहे हैखं कृणुहि भोजनानि जे बर्हिखो नम उक्तिं जजन्ति। उपयाम गृहीतोऽस्यश्विभ्यां त्वा सरस्वत्यै त्वेन्द्राय त्वा सुत्राम्ण एकदे जो निस्तेजसे त्वाभिर्जाय त्वा बलाय त्वा। नानाहि वान्देवहितग्गु सदस्कृतं मा सग्गु श्रीक्षाधं परमेव्योमन्न। सुरात्वमसि क्ष्मिणी सोम एकमामाहिगुसीः स्वाञ्जोनिमा विशन्ति। उपयाम गृहीतोऽस्याश्विनं तेजः सारस्वतं वीर्यमैन्द्रं बलम्। एकतेजो निर्मोदाय त्वानन्दाय त्वामहसे त्वा। तेजोऽसि तेजोमयि देहि वीर्यमसि वीर्यं मयि देहि बलमसि बलं मयि तेजोजोऽस्योजो मयि देहि मन्युरसि मन्युं मयि देहि सहोऽसि सहो मयि देहि। जाव्यग्रं विघूचिको भौभ्रेकं च रक्षति। श्येनं पततृणग्गु सिग्गु हग्गु सेमं पात्वग्गु हसः। जदापि पेखमातरं पुत्रः प्रमुदितोदयन्न। एतत्तदग्ने अनृणो भवाम्यहतौ पितरौ मया। संवृतस्थसम्मा भद्रेण प्रेङ्क्तविपरेतस्तविमा पाप्मना प्रेङ्क्तो। देवा जज्ञमतन्वत भेखजं बिखजाश्विना। वाचा सरस्वती बिखगिन्द्रायेन्द्रियाणि दधतः। दीक्षायैरूपगुषः पाणिप्रायणीयस्य तोक्मानि। क्रयस्य रूपगु सोमस्य लाजाः सोमाग्गुशवो मधु। आतिथ्यरूपं मासरं महावीरस्य नग्नहुः। रूपमुपसदामे तत्तिस्रो रात्रिः सुरासुता। सोमस्य रूपं क्रीतस्य परिसृत्परिखिच्यते। अश्विभ्यां दुग्धं भेखजमिन्द्रायैन्द्रग्गु सरस्वत्याम्। आसन्दीरूपग्गु राजा सन्ध्यै वेद्यै कुम्भीसुराधानी। अन्तर उत्तर वेद्यारूपङ्कारोतरो विखग। वेद्याभेदिः समाप्यते बर्हिखा बर्हिरिन्द्रियम्। जूपेन जूप आप्यते प्रणीतो अग्निरग्निना। हविर्दानञ्जदश्विनाग्निद्रं जत्सरस्वती। इन्द्रायैन्द्रग्गु सदस्कृतं पत्नीशालङ्गारेह पत्यः। प्रैखेभिः प्रैखानाप्नोत्यप्रीभिराप्रीर्जद्दस्य। प्रयाजेभिरनुयाजन्वखट्कारेभिराहुतिः। पशुभिः पशूनाप्नोति पुरोडाशैरेहविगुख्या। छन्दोभिः सामिधे निर्जज्जाभिर्बखट्कारान्न। धानाः करम्भः सक्तवः परिवापः पयोदधि।
सोमस्य रूपगुहविघ आमिक्षाभाजिनं मधु धानानाग्गुरूपं कुवलं परिवापस्य गोधूमाः सक्तूनाग्गुरूपं बदरमुपवाकाः करम्बस्य पयसो रूपं जद्यवादध्नो रूपं कृकन्धूनि सोमस्य रूपं वाजिनग्गु सौम्यस्य रूपमामिक्षाम् आश्रावयेति स्तोत्रियाः प्रत्याश्रावो अनुरूपः जजेति धाज्यारूपं प्रगाधाजेयजामहः अर्धरेचैरुक्थानाग्गुरूपं पदैराप्नोति निविदः प्रणवैः शस्त्राणाग्गुरूपं पयसा सोम आप्यते अश्विभ्यां प्रातः सवनमिन्द्रेणैन्द्रं मध्यन्दिनं वैश्वदेवग्गु सरस्वत्या तृतीयमाप्तग्गु सवनं वायव्यैर्वायव्यान्याप्नोति सतेन द्रोणकलशं कुम्भिभ्यामम्बृणौ सुते स्थालीराप्नोति जजुर्भिराप्यन्ते ग्रहग्रहैस्तोमाश्च विष्टुतिः छन्दोभिरुक्था शस्त्राणि साम्नाववृध आप्यते इडाभिर्भक्षानाप्नोति सूक्तवाकेनाशिखः शञ्जुना पत्नी सञ्जाजान्समिष्टयजुषा सग्गुस्थम् व्रतेन दीक्षामाप्नोति दीक्षयाप्नोति दक्षिणम् दक्षिणा श्रद्धामाप्नोति श्रद्धया सत्यमाप्यते एतावद्रूपं यज्ञस्य यद्देवैर्ब्रह्मणा कृतं तदेतत्सर्वमाप्नोति यज्ञे सौत्रामणिसुते सुरावन्तं बरेहि खदग्गु सुवीरं यज्ञग्गु हिन्वन्ति महिखा नमोभिः दधानाः सोमं दिवि देवता सुमदेमेन्द्रं यजमानाः स्वर्काः जस्ते रसः संवृत ओखधीखु सोमस्य शुक्मः सुरया सुतस्य तेन जिन्व यजमानं मदेन सरस्वतीमश्विनाविन्द्रमग्निं जमश्विनानमुचेरा सुरादधि सरस्वत्य सुनोदिन्द्रियाय इमन्तग्गु शुक्रं मधुमन्तमिन्दुग्गु सोमग्गु राजानमिह भक्षयामि जदत्र रिक्तग्गुरसिनः सुतस्य जदिन्द्रो अपि वच्छचिभिः अहं तदस्य मनसा शिवेन सोमग्गुराजानमिह भक्षयामि पितृभ्यः स्वधायिभ्यः स्वधा नमः पितामहेभ्यः स्वधायिभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायिभ्यः स्वधा नमः अक्षन्पितरो मीमदन्तपितरोति त्रिपन्तपितरः पितरः शुन्दध्वं पुनन्तु मा पितरः सौम्यासः पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण शतायुखा पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण शतायुखा विश्वमायुर्विष्णवै अग्न आयुगुघि पवस आसुवोर्जमि खञ्चनः आरे बाधस्वदुच्छुनाम् पुनन्तु मा देवजनाः पुनन्तु मनसा धियः पुनन्तु विश्वाभूतानि जातवेदः पुनीहि मां पवित्रेण पुनीहि मा शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुं रनु जत्ते पवित्रमर्चिक्यग्नेभिः तदमन्तरा ब्रह्मतेन पुनातु मां पवमानः सो अद्य नः पवित्रेण विचरेखणिः जहापोतास पुनातु माम् उभाभ्यां देव सवितः पवित्रेण सवेन च मां पुनीहि विश्वतः वैश्वदेवी पुनति देव्या गाद्यस्यामिमा भव्यस्तन्वो वीतपृष्ठाः
तया मदन्तः सधमादेकुव्यग्स्यामपतयोरयीणाम् जे समानाः समनसः पितरो जमराज्ये ते खंलोकाः स्वधानमो जज्ञो देवे खुकल्पदाम् जे समानाः समनसो जीवा जीवे खुमामकाः ते खाग्गुश्रीर्मयि कल्पतामस्मिल्लोके शतग्गुसमाः द्वे सृति अश्रेणवं पितॄणामहं देवानामुतमर्त्यानाम् ताभ्यामिदं विश्वमेजत्समेति जदन्तरा पितरं मातरं च इदग्गुहविः प्रजननं मे अस्तु दशवीरग्गु सर्वगणग्गुस्वस्तये आत्मसनि प्रजासनि पशुसनि लोकसन्यभयसनि अग्निः प्रजां बहुलां मे करोत्वन्नं पयोरेतो अस्मासु दत्त उदीरतामवर उत्परास उन्मध्यमाः पितरः सौम्यासः असुञ्ज ईयुरवृकारितद्नास्ते नो वन्तु पितरो हवेखु अंगिरसो नः पितरो न वग्वा अदर्भाणो भृगवः सौम्यासः तेखां भयग्गु सुमतौ जज्ञियानामपि भद्रे सौमनसे स्याम जेनः पूर्वे पितरः सौम्यासो नूहिरे सोमपीठं वसिष्ठाः ते बृजमः सग्गुरराणो हविगुक्षुषन्नुषद्भिः प्रतिकाममत्तु त्वग्गु सोम प्रचिकितो मनीखत्वग्गुरजिष्ठमनुने क्षिपन्धम् तव प्रणीति पितरो न इन्दो देवे खुरत्नमभजन्त धीराः त्वया हिनः पितरः सोम पूर्वे कर्माणि चक्रुः पवमानधीराः वन्वन्नवातः परिधिम्रपूर्णवीरे वीरश्वैर्मघवा भवानः त्वग्गु सोम पितृभिः संविदानो नुद्यावा पृथिवी आततन्ध तस्मै त इन्दो हविषाविधेमभयग्गुस्याम पतयोरयीणाम् बर्हि खदः पितर उत्तिर्वागिमावो हव्याचक्रेमा जुगध्वम् त आगतावसाशन्तमेनाधानः शञ्जोररपो दधाद आहं पितरेन् सुविदत्राम् अवित्सिनपातं च विक्रमणं च विष्णोः बर्हि खदो जे स्वधया सुतस्य भजन्त पित्वस्त इहागमिष्ठाः उपहूताः पितरः सौम्यासो बर्हि खेखु निधिखु प्रियेखु त आगमन्तु त इह श्रुवन्त्वधिब्रुवन्तु देवन्त्वस्मन्न आयन्तु नः पितरः सौम्यासोऽग्निह्वात्ताः पतिभृद्देवयानैः अस्मिन् यज्ञे स्वदयामदन्तो दिब्रुवन्तु देवन्त्वस्मन्न अग्निह्वात्ताः पितर एह गच्छत सदः सदः सदत सुप्रणीतयः अत्ताह विगुहि प्रयतानि बर्हिख्यधारयिगु सर्ववीरं दधातन जे अग्निघवात्ता जे अनग्निघवात्ता मध्ये दिवाः स्वधयामादयन्ते तेभ्यः स्वराडसुनीतिमेताञ्जधा वसन्तन्वङ्कल्पयाति अग्निघवात्ता नृतुमतो हवामहे नाराशग्गुसे सोमपीधञ्ज आशुः तेनो विप्रासः सुहवा भवन्त्वग्स्याम पतयोरयीणाम् आच्याजानु दक्षिणतो निखद्ये मञ्जद्नमभिगृणीत विश्वे माहिगुशिष्टपितरः केनचिन्नोचिद्व आगः पुरुहताकराम आसीनासो अरुणीनामुपस्थेर इन्दत्तदाशुघे मर्त्याय पुत्रेभ्यः पितरस्तस्य वसवः प्रयच्छत त इहोर्जन्दधात जमग्ने कव्यवाहनत्वं चिन्मन्यसेरयिम्
तन्नो गीर्भिः श्रवाज्झन् देवत्रापनयाजुजम् जो अग्निः कव्यवाहनः पितरेण्यक्षदरेता वृधः प्रेदुहव्यानि वोचति देवेभ्यश्च पितरेभ्य आ त्वमग्न ईडितः कव्यवाहना वाड्डव्यानि सुरभीणि कृत्वी प्रादाः पितरेभ्यः स्वदयाते अक्षन्नद्धित्वं देवप्रयदा हविगुहि जे चेह पितरो जे च नेह जांश्च विद्मजां ऊच न प्रविद्म त्वं वेत्थ जति ते जातवेदः स्वधा बिर्जद्नग्गु सुकृतञ्जुषस्व इदं पितरेभ्यो नमो अस्त्वद्यजे पूर्वासो ज उपरास ईयुः जे पार्थिवे रजस्यानि कत्ता जेवानूनग्गु सुव्रेजना सुविक्षु अधा जधानः पितरः परासः प्रत्नासु अग्न रेतमा शुखाणाः शुचिदयन्दिदिति मुक्तशासः क्षामा बिन्धन्तो अरुणीरपभ्रन्न उशन्तस्त्वानि धीमज्जुषन्तः समिधीमहे उषन्नुषद आवह पितरेन्हविखे अत्तवे अपाम्भेनेन नमुचेः शिर इन्द्रोदवर्तयः विश्वाजदजयस्पृधः सोमो राजामृतग्गुसुधरेजिखेणाजहन्मृत्युम् ऋतेन सत्यमिन्द्रियं विपानग्गु शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु अद्यः क्षीरं व्यपिबत्कृङ्गाङ्गिरसो धिया ऋतेन सत्यमिन्द्रियं विपानग्गु शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु सोममद्यो व्यपिबच्छन्दसाहग्गुसः शुचिखद ऋतेन सत्यमिन्द्रियं विपानग्गु शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु अन्नात्परिसृतो रसं ब्रह्मणा व्यपिबत्क्षत्रं पयः सोमं प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानग्गु शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु रेतो मूत्रं विजहाति जोनिं प्रविशदिन्द्रियं गर्भोजरायुणावृत उल्बञ्जहाति जन्मनां ऋतेन सत्यमिन्द्रियं विपानग्गु शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु दृष्ट्वा रूपे व्याकरोत्सत्यानृते प्रजापतिः अश्रद्धामनरेते दधाच्छ्रद्धग्गु सत्ये प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानग्गु शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु भेदेन रूपे व्यपिबत्सुतासुतौ प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानग्गु शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु दृष्ट्वा परिसृतो रसग्गु शुक्रेण शुक्रं व्यपिबत्पयः सोमं प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानग्गु शुक्रमन्दस इन्द्रस्येन्द्रियमिदं पयोमृतं मधु शीसेन तन्त्रं मनसा मनीखिण ऊर्णा सूत्रेण कवयो भयन्ति अश्विना जज्ञग्गु सविता सरस्वतीन्द्रस्य रूपं वरुणो विखज्यन्न तदस्य रूपममृतग्गु शचीभिस्तिस्रो ददुर्देवताः सग्गुरराणाः लोमानिषःपैर्बहुधा न त्वक्मभिस्त्वगस्य माग्गुसमभवन्नलाजाः तदश्विना विखजा रुद्रवर्तनी सरस्वती वयति पेशो अन्तरम् अस्थिमज्जानं मासरैः कारोतरेण दधतो गवान्त्वचि सरस्वती मनसा पेशलं वसुना सत्याभ्यां भयति दर्शतं बभुः रसं परिसृता नरोहितन्नग्नहृद्धिरस्तसरन्नभेम
पयसा शुक्रममृतं जनित्रगु सूरयामुत्रज्जनयन्तरेतः अपामतिं दुर्मतिं बाधमाना उवद्यं वातगु सब्वन्तदारात इन्द्रः सुत्रामहृदयेन सत्यं पुरोडाशेन सविता जजान जकृत्क्लोमानं वरुणो विखज्यन्मतस्ते वायव्यैर्नमिनाति पित्तम् अन्त्राणि स्थालिर्मधुपिन्वमाना गुदाः पात्राणि सुदुघानधेनुः श्येनस्य पत्रन्न प्लीहा शचीभिरा सन्दीनाभिरुदरन्न माता कुम्भवनिष्ठुर्जनिता शचीभिर्जस्मिन्नग्रे जोन्याङ्गर्भो अन्तः प्लाशिर्व्यक्तः शतधार उत्सो दुहेन कुम्भी स्वधां पितृभ्यः मुखगु सदस्य शिर इत्सतेन जिह्वा पवित्रमश्विना संसरस्वती चप्पन्नपायुर्भिखगस्य भालो वस्तिर्न शेपो हरसातरस्वी अश्विभ्यां चक्षुरमृतं ग्रहाभ्यां चागेन तेजो हविखाश्रेतेन पक्ष्माणि गोधूमैः कुवलैरुतानि पेशो न शुक्रमसितं वसाते अविर्न मेघो न सिविर्जाय प्राणस्य पन्था अमृतोग्रहाभ्याम् सरस्वत्युपवाकैर्व्यानन्नस्यानि बर्हिर्बदरैर्जजान इन्द्रस्य रूपं रेखभो बलाय कर्णाभ्यग्श्रोत्रममृतं ग्रहाभ्याम् जवान बर्हिर्भ्रुवि केसराणि कृकन्दुजज्ञे मधुसारगं मुखाद आत्मन्नुपस्थेन ब्रेकस्य लोम मुखेश्मश्रूणि न व्याघ्रलोम केशान शीरेखन्यशसे श्रियै शिखासिगुहस्य लोमत्विहिरिन्द्रियाणि अङ्गान्यात्मन्विखजातदश्विनात्मानमङ्गैः समधात् सरस्वती इन्द्रस्य रूपगुशतमानमायुश्चन्द्रेण ज्योतिरमृतं दधानाः सरस्वती जोन्याङ्गर्भमन्दर्शविभ्यां पत्नी सुकृतं बिभर्ति अपाग्गुरसेन वरुणो न साम्निन्द्रगुश्रियै जनयन्नप्सुराजा तेजः पशूनाग्गुहविरिन्द्रियावत्परिसृता पयसा सारघं मधु अश्विभ्यां दुग्धं विखजा सरस्वत्या सुता सुताभ्याममृतः सोम इन्दुः हरिः ॐ क्षतरस्य योनिः।